श्रीपादुकासहस्रम्। इन्द्रनीलपद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। हरिणा हरिणीलैश्च हरिणा हरिणीलैश्च हरिणा हरिणीलैश्च प्रतियत्नवतीं सदा प्रतियत्नवतीं सदा प्रतियत्नवतीं सदा अयत्नलभ्यनिर्वाणाम् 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 आश्रये मणिपादुकाम् आश्रये मणिपादुकाम् आश्रये मणिपादुकाम् हरिरत्न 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 मरीचयस्तवैते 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 नवनीलिरस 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 निर्विशेषवर्णा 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 श्रुतिमूर्धनी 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 शौरिपादरक्षे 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 फलितानुद्भव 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 भेषजं भवन्ति भेषजं भवन्ति भेषजं भवन्ति अलकैरिव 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 बिम्बितैः श्रुतीनां बिम्बितैः श्रुतीनां बिम्बितैः श्रुतीनां हरिनीलैः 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 सृजसि त्वमुन्मयूखैः सृजसि त्वमुन्मयूखैः सृजसि त्वमुन्मयूखैः कमलादयितस्य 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 पादरक्षे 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 करुणो धन्वति करुणो धन्वति करुणो धन्वति शैवलप्ररोहान् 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 अनघैः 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 हरिनीलपद्धतीनां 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 प्रथमानैः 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 मणिपादुके मयूखैः मणिपादुके मयूखैः मणिपादुके मयूखैः अधरीकुरुषे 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 रथाङ्गपाणेः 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 अमितामूर्ध्वम् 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 अवस्थितस्य कान्तिम् अवस्थितस्य कान्तिम् अवस्थितस्य कान्तिम् चरणावनी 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 भाति सह्यकन्या भाति सह्यकन्या भाति सह्यकन्या हरिनीलद्युतिभिः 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 तवानुविद्धा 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 वसुधेवसुतस्य वसुदेवसुतस्य वसुदेवसुतस्य रङ्गवृत्तेः। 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 यमुनेव। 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 स्वयमागता समीपम्। स्वयमागता समीपम्। स्वयमागता समीपम्। अवधीरित। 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 देवतान्तराणाम्। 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 अनघैस्त्वम्। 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 मणिपादुके मयूखैः। मणिपादुके मयूखैः। मणिपादुके मयूखैः। हरिनील। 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 समुद्भवैर्विधत्से। समुद्भवैर्विधस्ते। समुद्भवैर्विधत्से। हरिसारूप्यम्। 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 अयत्नतो जनानाम्। अयत्नतो जनानाम्। अयत्नतो जनानाम्। नेत्रेषु पुंसाम्। नेत्रेषु पुंसाम्। नेत्रेषु पुंसाम्। तव पादरक्षे। तव पादरक्षे। तव पादरक्षे। नीलाश्मभासा। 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 निहिताञ्जनेषु। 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 श्रिया समम्। श्रिया समम्। श्रिया समम्। संश्रितरङ्गकोशः। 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 निधिस्वयम्। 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 व्यक्तिमुपैति नित्यम्। व्यक्तिमुपैति नित्यम्। व्यक्तिमुपैति नित्यम्। अभङ्गुराम्। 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 अच्युतपादरक्षे। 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 मान्याम्। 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 महानीलरुचिं त्वदीयाम्। महानीलरुचिं त्वदीयाम्। महानीलरुचिं त्वदीयाम्। निःश्रेयसद्वार। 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 कवाटिकायाः। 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 शङ्के समुत्पाटन। शङ्के समुत्पाटन। शङ्के समुत्पाटन। कुञ्चिकां नः। कुञ्चिकां नः। कुञ्चिकां नः। जीवयति। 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 अमृतवर्षिणी प्रजाः। अमृतवर्षिणी प्रजाः। अमृतवर्षिणी प्रजाः। तावकी। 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 दनुजवैरिपादुके। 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 घोरसंशरण। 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 घर्मनाशिनी। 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 काळीकेव। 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 हरिनीलपद्धतिः। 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 शतमकोपल। शतमखोपल। शतमखोपल। भङ्गमनोहरा। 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 विहरसे। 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 मुरमर्दनपादुके। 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 मणिकिरीटगणेषु। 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 दिवौकसां। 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 मधुकरीव। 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 मनोरमपङ्क्तिषु। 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 कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।